हरि ओम। अद्य इयं या कक्षा अस्माभिः स्वीक्रियते एषा खलु चरमा कक्षा अस्ति। समास विचारः इति अद्यतनस्य अस्माकं विषयः अस्ति। एकं क्षणम्। स्क्रीन दृश्यते किल? स्क्रीन दृश्यते? नैव दृश्यते वा? आम्, दीपकः वदति दृश्यते, एवं च केशवः कथयति न दृश्यते। एवं कथम्? यदि दृश्यते तर्हि सर्वेभ्यैव न दृश्यते वा? अस्तु, पुनः करोमि। साधना में अत्र आगता अस्ति। अद्य वयं समासविचारः इति विषयम् अधिकृत्य किञ्चित् विचारयामः। सामान्यरूपेण समासस्य भेदाः इति सर्वेषां प्रायः ज्ञानं भवति। अतः समासभेदाः इति अत्र मया निरूपयितुं नेष्यते। ये खलु अश्रुतपूर्वाः विषयाः, तादृशः विषयः केचन अत्र मया उपस्थाप्यन्ते। तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः, एवं रीत्या अत्र प्रतिपादने नाहम् उपस्थितः। तथापि वैयाकरणानाम् अत्र शोधार्थीनां काचित् दृष्टि अन्यस्मिन् पथि मया नेतुम् इष्टा इति कृत्वा तथा भूता अत्र किञ्चित् विचारः उपस्थाप्यते। भवन्तः जानन्ति अत्र शोधार्थिनः व्याकरणशास्त्रस्य समुपागताः वर्तन्ते। अतः तेषां शोधपरादृष्टि मद्व्याख्यानेन कथं भवेत् इति अत्र किञ्चित् प्रतिपादयितुम् इच्छामः। नाम अस्माकीना या शास्त्रीया परंपरा अस्ति, सा शास्त्रीया परंपरा प्रायः अद्यत्वे लुप्ता सती इव दृश्यते। अतः कथम् अस्माकं पूर्वजाः सर्वेषामपि मूलग्रन्थानां टीकां लिखितवन्तः। अद्यत्वे केवलं हिन्द्या याः टीकाः मूलग्रन्थानाम् उपलभ्यन्ते, ताः एव टीकाः पठित्वा आत्मानं धन्यं मन्यन्ते जनाः, शोधार्थिनः, अध्यापकाश्च। किन्तु अस्माकं पूर्वजैः तत्तत् शास्त्र विद्वद्भिः याः टीकाः लिखिताः सन्ति, तासु टीकासु काचित् विशिष्टा प्रतिभा अस्माभिः परिलक्ष्यते। सा च टीका
अथवा ताश्च टीका अस्माभिः अवश्यम् अध्येतव्याः। तर्हि प्रायः अध्ययन काले गुरवः तत्र तत्र टीकासु निक्षिप्तान् विषयान् कदाचित् बोधयन्ति। अत्र भवन्तः यावन्तः अत्र व्याकरण संबद्धाः अत्र सन्ति अथवा साहित्यशास्त्रे ये शोधार्थिनः सन्ति, दर्शने वा ये सन्ति, तेषां शास्त्रेषु तत्र प्रसंगनिरूपणं प्रायः विधीयते। अन्येषु ग्रंथेषु तथा प्रसंगनिरूपणम् अस्ति नाहं वेद्मि, किन्तु शास्त्रीयेषु ग्रंथेषु तत्र प्रसंगनिरूपणम् अस्माभिः अवश्यं विधीयते। तर्हि अत्र प्रश्नः एवमस्ति, श्रीमता भट्टोजी दीक्षितेन सिद्धांत कौमुद्यां तावत् अष्टाध्यायीम् अतिक्रम्य सिद्धांत कौमुद्याः रचना कृता। तत्र आदौ यथा क्रम भगवता पाणिन्याचार्येण अनुष्ठितः तथैव क्रमः श्रीमता भट्टोजी दीक्षितेन स्वीये ग्रंथे नैव अनुष्ठितः। नाम आदौ संज्ञा प्रकरणं भवति, ततः परं परिभाषा प्रकरणं, संधि प्रकरणं, अजंत नाम षड्लिंग प्रकरणं, अव्यय प्रकरणं, स्त्रीप्रत्यय प्रकरणं, कारक प्रकरणं, ततः परं समास प्रकरणस्य निरूपणं श्रीमता भट्टोजी दीक्षितेन स्वीये सिद्धांत कौमुदी आख्ये ग्रंथे अवलंबितः। तर्हि इदानीं तत्र यदा गुरवाः पाठयन्ति तदानीं ये खलु जिज्ञासवाः छात्राः, व्युत्पन्नाः छात्राः कक्षायां भवन्ति, ते अवश्यं पृच्छन्ति आचार्याः कारक प्रकरण निरूपणात् परं कस्मात् कारणात् श्रीमान भट्टोजी दीक्षितः समास प्रकरणस्य निरूपणं विदधाति इति प्रश्नः तत्र अवश्यं जागर्ति। अध्यापकैः अस्माभिः अवश्यं सच विषयः निरूपणीयः वक्तव्यश्च भवति। तर्हि तथैव अस्माभिः यथा तत्र टीका ग्रंथेषु प्राप्यते तथैव अत्र अस्माभिः किंचित निरूप्यते। एवं रीत्या यदि अस्माकं दृष्टि भविष्यति तर्हि तथैव अस्माभिः शोधकर्मणि अनुष्ठानं कर्तुं शक्यते। तर्हि समासः कः इति यत् स्लाइड् अस्ति तदनन्तरं वयं स्वीकुर्मः। आदौ अत्र गच्छामः। न असंगतं प्रयुञ्जीत इत्यस्ति। एतद् वचनं शास्त्रेषु अस्माभिः असकृत् प्राप्यते। न असंगतं प्रयुञ्जीत। लोकेपि वयं वदामः कदाचित् वार्ता संदर्भे, प्रायः वयं पश्यामः, वयं कमपि किमपि पृच्छामः तदानीं सः श्रुत्वा पृष्टस्य प्रश्नस्य उत्तरं न ददाति, अपि तु अन्यथैव तद् असंबद्धम् एव प्रतिपादयति। अथवा व्याख्यानेषु वयं पश्यामः, यदा व्याख्यानाय कञ्चन विद्वांसं वयं आह्वयामः तदानीं यदि असौ सज्जां कृत्वा न आयाति तदानीं इतस्ततः असंबद्धं सर्वं प्रतिपादयति। तर्हि शास्त्रकारः कथयन्ति नासंगतं प्रयुञ्जीत। यदि तद्दिने यस्य प्रसंगः, यस्य संगतिः, तस्यैव तत्र निरूपणं व्याख्यानं वा कर्तव्यं भवति। किन्तु लोके अधुना पश्यामः, कमपि वयं किमपि पृच्छामः, सः श्रुतः विषयः तेन तं विषयम् अधिकृत्य उत्तरं न यच्छति, अन्यदेव किञ्चित् किञ्चित् प्रतिपादयति।
अतः लोकेऽपि तथा न येन केनापि भाव्यं, शास्त्रेष्वपि तथा येन केनापि न भाव्यम्, अतएव न असंगतम प्रयुंजीत। असंगति अथवा असंगत का प्रयोग संगत के संदर्भ में नहीं करना चाहिए इत्यर्थः। न असंगतम प्रयुंजीत अर्थात यद्यद् अनंतरम निरूप्यम तत्तत् संगतम भवेत् इत्यर्थः। नासंगतम प्रयुंजीत इत्यस्यैव अर्थः यद्यत् अनंतरम निरूप्यम नाम एकस्य विषयस्य निरूपणात् परं यदा अपरस्य विषयस्य निरूपणम् अस्माभिः क्रियते तदानीम् एवं रीत्या तत्र संगतिः वक्तव्या भवति। यथा सिद्धान्तकौमुद्यां कारक प्रकरणानन्तरं समास प्रकरणस्य निरूपणं क्रियते तर्हि तत्र कः सम्बन्धः, कस्मात् कारणात् कारक निरूपणात् परं तत्र समास निरूपणं दीक्षितेन विधीयते। तर्हि तत्र संगति वक्तव्या भवति। नाम यदा एकस्य विषयस्य निरूपणं जातं ततः परम् अन्यस्य विषयस्य यदा निरूपणं उपक्रम्यते तदानीं तत्र संगतिः वक्तव्या भवति। तर्हि तत्र आदौ इयं जिज्ञासा समुदेति का इयं संगतिः नाम संगति पदार्थः कः, तर्हि तल्लक्षणं टीका ग्रन्थेषु एवं अस्माभिः उपलभ्यते। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगतिः इति संगतेः लक्षणम् अस्माभिः उपलभ्यते। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगतिः इति संगतेः लक्षणम्। तर्हि इदं लक्षणं भवद्भिः श्रुतम्। एतस्य लक्षणस्य यावत् अस्माभिः समन्वयः न विधीयते तावत् लक्षणेन एतेन न किंचित् वयम् अवगच्छामः। अतः एतस्य लक्षणस्य अस्माभिः इदानीं समन्वयः क्रियते। समन्वये सत्येव अस्माभिः तत्र कारक निरूपणात् परं समास निरूपणस्य संगतिः प्रतिपादयितुं शक्यते। इदानीं प्रकृते अस्माभिः कारक निरूपणात् परं समास निरूपणस्य संगति का इति इदं यल्लक्षणं तद् लक्षण मुखेन अस्माभिः इदानीं विचार्यते। पश्यन्तु भवन्तः एतस्य कथं समन्वयः अत्र कृतः अस्ति। प्रायः एतादृशः विचारः लक्षणं तावत् लभ्यते टीका ग्रन्थेषु, किन्तु समन्वय प्रकारः न क्वचिदपि लभ्यते। भवन्तः पश्यन्तु यां काम् अपि टीकां तत्र एवं रीत्या लक्षणम् अवश्यं लभ्यते, किन्तु तत्र यः समन्वय प्रकारः अस्ति सः समन्वय प्रकारः नैव उपलभ्यते। अयं च समन्वय प्रकारस्तु गुरुमुखादेव अस्माभिः श्रोतव्यः भवति। तर्हि यथा मया गुरुणा अधीतं तथैव अत्र किञ्चित् निरूप्यते। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषयस्मरणानुकूल संबंधः संगतिः लक्षण समन्वयश्च इत्थं भवति। एकैकं तत्र दलं गृहीत्वा तस्य अर्थः कः इति अत्र मया अलेखि। विभक्त्यर्थ निरूपणानन्तरं समासार्थ निरूपणे अत्र संगतिः कथमस्ति इति चेत् अनन्तराभिधानं तत्र लक्षणे एकं दलम् आदौ अस्माभिः अत्र लिखितम्। अनन्तराभिधानं नाम अनन्तराभिधानम् अत्र किमस्ति, समासार्थ निरूपणं नाम कारकस्य निरूपणात् परं समासार्थ निरूपणं विधीयते। तर्हि अनन्तराभिधानम् अभिधानं नाम कथनं प्रतिपादनम् इत्येव। अनन्तरा नाम पश्चात् इत्यर्थः। तर्हि पश्चात् सर्वथा पूर्वं प्रति साकांक्षं भवति। अनन्तरा इति यः शब्दः स च शब्दः सर्वथा पूर्व निरूपितः भवति, नाम पूर्वस्मिन् तस्य नित्य आकांक्षा भवति। तर्हि
अनन्तराभिधानम् इत्युक्ते यत्किंचित् पूर्वनिरूपित अनन्तरम् एव अत्र ग्राह्यं। तर्हि अनन्तराभिधानं नाम अत्र किमस्ति प्रकृते अस्माभिः लक्षणसमन्वयः कुत्र विधीयते समासे विधीयते। तर्हि अनन्तराभिधानं समासार्थनिरूपणं कारकात् अनन्तराभिधानं समासार्थनिरूपणम् इत्यर्थः। एवञ्च एकस्य दलस्य अस्माभिः अत्र अर्थः कृतः अनन्तराभिधानं समासार्थनिरूपणम्। तत् समासार्थनिरूपण नाम तत्प्रयोजक जिज्ञासा। समासार्थनिरूपण प्रयोजिका जिज्ञासा का अस्ति तर्हि एतावत्पर्यन्तं प्रयोजक जिज्ञासा लक्षणस्य लक्षणे यद् द्वितीयं दलमस्ति तदर्थः प्रोच्यते। अनन्तराभिधानं समासार्थनिरूपणं तत् समासार्थनिरूपण प्रयोजक जिज्ञासा कीदृशी जिज्ञासा अस्ति समासार्थज्ञानं मे भवतु इत्याकारक इच्छा रूपा जिज्ञासा। पश्यन्तु कारक निरूपणात् परं समासार्थः निरूप्यते। तर्हि समासार्थ निरूपण प्रयोजिका जिज्ञासा अस्माकीना कीदृशा भवति अथवा भट्टोजी दीक्षितस्य समासार्थ निरूपण प्रयोजिका जिज्ञासा अवश्यं काचित् तत्र भवत्येव। तर्हि प्रयोजिका नाम जनिका इत्यर्थः। तर्हि समासार्थ निरूपण प्रयोजक जिज्ञासा समासार्थ ज्ञानं मे भवतु इति इच्छा रूपा एव श्रीमतः भट्टोजी दीक्षितस्य अस्ति। एवञ्च अनन्तराभिधानं समासार्थनिरूपणं तत्समासार्थनिरूपण प्रयोजक जिज्ञासा समासार्थ ज्ञानं मे भवतु इत्याकारक इच्छा रूपा एव अत्र जिज्ञासा अस्ति। एवं पुनः तृतीयं दलं प्रति गच्छामः ज्ञानं प्रति। अनन्तराभिधान इति गृहीतं प्रयोजक जिज्ञासा इति गृह्येतं तज्जनकं ज्ञानं तर्हि तादृशजनकं ज्ञानं किं भवति नाम समासार्थ ज्ञानं मे जायताम् इत्याकारिकाया इच्छा अस्ति तस्याः इच्छायाः जनकं यत्किंचित् ज्ञानं भवति। तर्हि प्रकृते समासार्थ ज्ञानं मे जायताम् इत्याकारिकाया इच्छा अस्ति तद् इच्छाजन्यं ज्ञानम् अत्र अवश्यं किञ्चित् वक्तव्यं। तर्हि अत्र भवति तादृश इच्छाजनकं ज्ञानं समासार्थ ज्ञानं मदिष्ट साधनं नाम सकलस्यापि जनस्य तत्तत् कार्यं प्रति प्रवृत्तौ तत्र कारणद्वयं भवति इति भवन्तः जानन्ति। नाम इदं मदिष्ट साधनम् इदं मत्कृत साध्यम् इति सकल प्रवृत्तित्वावच्छिन्नं प्रति ज्ञानद्वयं कारणं भवति। तर्हि अत्र समासार्थ ज्ञानं मदिष्ट साधनं मत्कृति साध्यम् इत्याकारकं ज्ञानं भवत्येव। तर्हि एतावता तादृश इच्छारूपजनकं ज्ञानं समासार्थ ज्ञानं मदिष्ट साधनं। यतो हि सकलस्यापि लोकस्य प्रवृत्ति यत्किंचित् तत्र उद्देश्यं वीक्षैव भवति अतएव तत्र आभाणकं प्रचलति तत्र प्रयोजनम् अनुदिश्य न मन्दोऽपि प्रवर्तते इति रीत्या तत्र व्यवहारः लोके दृश्यते। तर्हि इच्छाजनकं ज्ञानं समासार्थ ज्ञानं मदिष्ट साधनम् इत्याकारकं ज्ञानं तज्ज्ञान विषयः। तर्हि अत्र विषय पदार्थः अस्ति। इदानीं चतुर्थे सोपाने विषयः अत्र कः अस्ति नाम जिज्ञासा जनक ज्ञान विषयः। तर्हि तज्ज्ञान विषयाणां तत्पदेन अत्र समासार्थ ज्ञानं मदिष्ट साधनम् इत्याकारकं ज्ञानं तज्ज्ञान विषयः अत्र भवति समासार्थः। एवं तत् समासार्थ स्मरणानुकूल संबंध इदानीम् अंतिमे सोपाने वयं भवामः। स्मरणानुकूल संबंध नाम यः समासार्थ रूपः विषयः अस्ति तद् समासार्थः यः कारकात् परं निरूपितः तत्र प्राग्निरूपिते विषये एतस्य कः संबंधः नाम समासार्थस्य कः संबंधः तर्हि अत्र उच्यते
विभक्त्यर्थाश्रित उद्देश्यता निरूपित समासार्थनिष्ठ विधेयता आश्रयत्व रूप संबंधा स्मरणानुकूल संबंधः अत्र कीदृशः विभक्त्यर्थ आश्रित उद्देश्यता निरूपित पश्यन्तु समासात् पूर्वं श्रीमता भट्टोजी दीक्षितेन तत्र विभक्तीनाम् अर्थः प्रतिपादितः कारक विचार प्रसंगे मया तत्र निरूपितं यत् कारक प्रकरणम् आहोस्वित् विभक्त्यर्थ प्रकरणम् उत सुबर्थ प्रकरणम् इति त्रिधा अस्माभिः व्यवहारः दृश्यते। तर्हि विभक्तीनाम् अर्थः एव तत्र कारक प्रकरणे निरूप्यते। एवं च विभक्त्यर्थ आश्रितं कार्यं भवति समास रूपं कार्यं। यावत् पर्यन्तं विभक्तेः अर्थः अस्माभिः न ज्ञायते तावत् पर्यन्तं समासः कर्तुं न शक्यते। तत्रापि आदौ तत्र समासेषु श्रीमता दीक्षितेन अव्ययीभाव प्रकरणस्य निरूपणं कृतमस्ति। तत्रापि अस्ति हेतुः किमर्थं नहि बहुव्रीहि समासस्य अथवा द्वन्द्व समासस्य निरूपणं कृतं कुतो वा आदौ अव्ययीभाव समासस्यैव निरूपणं क्रियते इति चेत् तत्रापि कश्चन विशिष्टः हेतुः अस्ति। भवन्तः पठन्ति यदा अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्यया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व योग पद्य सादृश्य संपत्ति शाकल्यान्त वचनेषु इति सूत्रम् अधीयते तदानीं तस्मिन् सूत्रे विभक्ति इति पदं श्रूयते। तत् सूत्रार्थः कीदृशः अव्ययं विभक्त्यर्थादिषु समर्थेन सुबन्तेन समस्यते इति तत् सूत्रार्थः। तर्हि तस्मिन् सूत्रे अव्ययं समर्थेन सुबन्तेन विभक्त्यर्थादिषु इत्युक्तमस्ति। तर्हि विभक्ति पदस्य तत्र उपादानात् ततः प्राक् विभक्त्यर्थः अस्माभिः अवश्यं ज्ञेयः। एवं किल यावत् पर्यन्तं विभक्त्यर्थ ज्ञानं न भवति तावत् पर्यन्तं तत् सूत्र घटकतया प्रविष्टस्य विभक्तेः ज्ञानं सुतरां न भवति। तस्मात् अत्र विभक्ति ज्ञानं जातं। ततः परं विभक्त्यर्थाश्रित उद्देश्यता निरूपितं कार्यं किमस्ति समासार्थनिष्ठ विधेयताश्रयत्व रूप संबंधा नाम कार्यम् इत्यर्थः। एवं च विभक्त्यर्थाश्रित यतो हि समासः सर्वत्रापि विभक्ति नाम ज्ञानं यदा भवति तदानीमेव भवति। चतुर्थी तत्पुरुषः चतुर्थी विभक्ति ज्ञानम् अपेक्षितम्। पंचमी तत्पुरुषः षष्ठी तत्पुरुषः अथवा पंचम्यर्थ बहुव्रीहि षष्ठ्यर्थ बहुव्रीहि एवं रीत्या तत्र पदज्ञानं यावन्न भवति तावत् पर्यन्तं समासः कर्तुं न शक्यते। अतः समासार्थः समासार्थ स्मरणानुकूल संबंधश्च विभक्त्यर्थ आश्रित उद्देश्यता निरूपित समासार्थनिष्ठ विधेयता आश्रयत्व रूप संबंधः इयमेव अत्र संगतिः। तर्हि प्रकृते इत्थं भूता एव अत्र संगतिः स्वीक्रियते। एवं च तत्र संगतिरपि षोढा भवति। षोढा संगति पदार्थः यथा अत्र प्रकृते सप्रसंगः उपोद्घातः हेतुता अवसरस्तथा निर्वाहकैक्यैक्य कार्यैक्ये षोढा संगतिरिष्यते इति षट् प्रकारिका संगति तत्र तत्र ग्रंथेषु भवति। अत्र प्रसंगः कः अस्ति इत्युक्ते स्मृतस्य उपेक्षानर्हत्वं प्रसंगः। तर्हि इदानीम् अव्ययं विभक्ति सूत्रे विभक्ति नाम कारक प्रकरणे विभक्तेः निरूपणं कृतमस्ति। तर्हि स्मृतस्य प्रतिपादितस्य विभक्त्यर्थस्य अग्रे करिष्यमाणे अथवा निरूपयिष्यमाणे प्रकरणे यत्पूर्वं स्मृतं विभक्त्यर्थः
तस्य उपेक्षा अत्र समासार्थ निरूपणे न कर्तव्या। यदि एवं भवति चेत् स एव अस्माभिः प्रसंगः इति कथ्यते। स्मृतस्य उपेक्षानर्हत्वं प्रसंगः। तर्हि प्रकृते प्रसंग रूप संगतिः अस्ति। नाम कारक प्रकरणात् अनन्तरं समासार्थ निरूपणे कः प्रसंगः? तर्हि अत्र उच्यते विभक्त्यर्थ आश्रित निरूपित किम इति विचारः अस्माकं मनसि आयाति। दीक्षितेन विभक्त्यर्थ आश्रित विभक्त्यर्थः निरूपितः। तर्हि विभक्त्यर्थ आश्रितं यत् कार्यं तत् किम् इति प्रश्नः सामान्येन सहजतया जायते। तर्हि विभक्त्यर्थ आश्रित तन्निरूपितं किम् इति विचारे समासस्यैव स्मरणं भवति। अतः तस्यैव प्रसंगः इदानीम् अस्ति। अतः तस्यैव भट्टोजी दीक्षितेन कारकात् परं निरूपणं कृतमस्ति। अन्य उपोद्घातः, हेतुता, अवसरः, निर्वाहकैक्य, कार्यैक्य एवं रीत्या तत्तत् ग्रंथेषु तत्तत् स्थलेषु कदाचित् उपोद्घातः भवति, कदाचित् हेतुता भवति, कदाचित् अवसरः भवति, कदाचित् निर्वाहकैक्य भवति, कार्यैक्य भवति इति तत्र एतेषां सर्वेषां प्रसंगा कः, उपोद्घाता कः, हेतुता कः, अवसरा कः, निर्वाहकैक्य कार्यैक्य किम्, एतेषां लक्षणानि तत्तद् ग्रन्थेषु निरूपितानि सन्ति। जिज्ञासुभिः छात्रैः तथा एव अधिकं ज्ञेयम्। तर्हि एतावता अस्माभिः किं ज्ञातम्? अत्र मम निरूपणस्य अयमेव अभिप्रायः, शास्त्राणाम् अध्ययनम् एवमेव विधेयम्। इदानीं शोधकर्मणि भवन्तः व्यापृताः सन्ति। तर्हि शोधे एतादृशः विषयः अवश्यं तत्र निरूपणीयाः भवन्ति। अद्यत्वे अस्माभिः किं परिलक्ष्यते शोधग्रन्थेषु? तत्र तिङन्तपदानां समीक्षणं, कृदन्तपदानां समीक्षणं, तत्र सिद्धान्तकौमुद्याः काशिका ग्रन्थयोः तुलना, एवं रीत्या बहूनि कार्याणि जातानि सन्ति। इदानीं शास्त्रेषु यत् विशिष्टं तत्त्वमस्ति, यानि तत्त्वानि शास्त्रेषु निगूढानि सन्ति, निक्षिप्तानि सन्ति, तादृशः पदार्थः अस्माभिः अग्रे आनेयः। तादृशान् विषयान् अधिकृत्य शोधार्थी शोधकार्यं कुर्यात्। इदानीं सामान्यरूपेण बहूनि वर्षाणि अत्र अतीतानि, एवमेव सरलरीत्या छात्राः शोधविषयं स्वीकुर्वन्ति, अनन्तरं यथा कथञ्चित् विलिख्य यच्छन्ति। तेन स्वीयस्य कदाचित् उद्धारः स्यात्, किन्तु संस्कृतभाषायाः, संस्कृतशास्त्राणाम्, अस्माकं ऋषीणां यत् अनुष्ठानम्, अस्माकं पूर्वजानां यत् कष्टं, तत् कष्टस्य अस्माभिः अनुभवः कर्तुं न शक्यते। यावत् पर्यन्तम् एतादृश पदार्थाः, इतोपि बहवः पदार्थाः सन्ति समासे, ते सर्वेपि पदार्थाः आनेयाः सन्ति। अस्तु, तर्हि इदानीम् अग्रे वयं गच्छामः। तर्हि समासः कः भवति? समासस्य किं वा निर्दुष्टं लक्षणं? वस्तुतस्तु एकपदी भवनं समासः इति तत्र लक्षणम् अस्माभिः सारल्येन क्रियते। तथापि शास्त्रेषु एतादृशं लक्षणं निर्दुष्टं कृतमस्ति। तर्हि तल्लक्षणं किमर्थम् एतादृशं निर्दुष्टं लक्षणं कृतमस्ति? एतत् सर्वम् अस्माभिः अवश्यं विचारणीयं भवति। व्याकरण शास्त्र प्रणेत्री पाणिन्यादि मुनिकृत संकेत संबंधेन समासपदवत्वं समासत्वं। तत्र एतादृश लक्षणे किं बीजमस्ति इति चेत्, यदा वयम् अव्ययी भावस्य लक्षणं कुर्मः तदानीं प्रायेण पूर्वपदार्थ प्रधानः अव्ययी भावः, एवं रीत्या लक्षणानि क्रियन्ते। किन्तु तानि लक्षणानि यानि कृतानि सन्ति तत्र दोषग्रस्तानि सन्ति।
तेषां दोषाणां प्राय इति पदस्य उपादानेन निराकरणं क्रियते तथापि तद् गौरवग्रस्तं भवति। अतः तद् लक्षणम् उद्ग्रन्थेषु अस्माभिः नाङ्गीक्रियते। यतोहि यस्य दोषस्य निराकरणाय किंचित दलस्य निवेशः भवति तदानीं तादृशं लक्षणं दोषग्रस्तम् इति तावत् विद्वांसाः शास्त्रकाराः कथयन्ति। इदं यत् लक्षणमस्ति इदं लक्षणं कुत्रापि नातिव्याप्तं भवति, नैव अव्याप्तं भवति, नैव च असंबद्धं भवति। अतः दोषत्रय शून्यत्वं समास लक्षणम् इदमेव अस्ति। अथवा एकार्थी भावापन्न समुदाय विशेषत्वं समासत्वम् इति वा लक्षणम् अस्माभिः समासस्य कर्तुं शक्यते। एकार्थी भावापन्न पद समुदाय विशेषः समासः इति वक्तुं शक्यते। इदानीं समासस्य अस्माभिः अत्र लक्षणं द्वयं कृतमस्ति। तर्हि इदानीं समासः कुत्र भवति इति इदानीं किञ्चित् व्याख्यायते। समासः कुत्र भवति कुत्र न भवति इति अवश्यं ज्ञेयं भवति। तदर्थं भगवता पाणिन्याचार्येण एकं सूत्रम् आरचितं समर्थः पदविधिः इति। एतत् सूत्रं ये यत्र वैयाकरणाः शोधार्थिनः सन्ति ते जानीयुः। इदं सूत्रम् अधिकृत्य भगवता भाष्यकारेण एकम् आह्निकमेव आरचितमस्ति, समर्थः पदविधि इति सूत्रं। तादृशम् इदं वैशिष्ट्यं भजमानं सूत्रं भवति। बहवः व्याकरणशास्त्रस्य विचाराः अत्र कृताः सन्ति। अहं तु चिन्तयामि कश्चन शोधार्थी समर्थापदविधिः इति सूत्रम् अधिकृत्य तत्र स्वीयः शोधः आरचनीयः। यतोहि समर्थापदविधि सूत्रे उद्योते ये विचाराः एवं च प्रदीपे ये विचाराः तेषां सर्वेषामपि विचाराणां तत्र सारः स्वीये शोधप्रबन्धे लेखनीयः। किंच तत्रत्याः ये विषयाः सन्ति ते विषयाः सम्यक्तया विज्ञाय तादृशः तत्र प्रतिपादितानां सर्वेषामपि विषयाणां सरलया स्वीये शोधे यदि निरूप्यते चेत् तदानीम् अग्रे आगन्तॄणाम् अध्येतॄणां महान् उपकारः भविष्यति। मन्येऽहं तादृशं कर्म एतावत् पर्यन्तं न जातमस्ति। तर्हि समर्थापदविधिः महाभाष्ये एकं सूत्रम् अधिकृत्य एकम् अहन्निकं रचितमस्ति भगवता भाष्यकारेण। चिन्तयन्तु कियन्तः तत्र विचाराः सन्ति। इदानीं समासार्थनिरूपणे अस्माभिः यावन्तः विचाराः मंजूषायां भूषणसारे वा दृश्यन्ते ते सर्वेपि विचाराः तत्र भगवता भाष्यकारेण कृताः सन्ति। तस्मिन् भाष्ये न केवलं वैयाकरणानामेव तत्र विचाराः निरूपिताः सन्ति, अपितु नैयायिकानां मीमांसकानामपि तत्र विचाराः निरूपिताः सन्ति। तर्हि कश्चन शोधार्थी अग्रे आगच्छेत् तत्र विद्यमानाः ये विषयाः नाम उद्योते प्रदीपे च ये सन्ति किंच भाष्यकारस्य तत्र कः अभिप्रायः एकैकं पदं गृहीत्वा यदि शोधकार्यं कुर्यात् चेत् सम्यक् भविष्यति इति। तर्हि तत्र समर्थापदविधि इति सूत्रम् एव अत्र नियामकमस्ति। समासः कुत्र भवति कुत्र न भवति। सामान्येन भवन्तः जानन्ति संस्कृतवाङ्मयं विना समासम् एकं पदमपि नाग्रे गच्छति। यतोहि काव्यं यत्किमपि वयं पठामः अथवा शास्त्रं यत्किमपि वयं पठामः अथवा पुराणानि पठ्यन्ते अन्यानि शास्त्राणि वा पठ्यन्ते पदे पदे समास भूयष्ठानि पदानि आयान्त्येव। यदि तत्र समास ज्ञानं न भवति तदानीं तत्रत्याः ये अर्थाः अस्माभिः सम्यक्तया अवगन्तुम् अशक्याः भवन्ति। अतः समास ज्ञानं सर्वेषां कृते आवश्यकं भवति। समास ज्ञानं न भवति चेत् तदानीं तत्र
विशाल सदृशं वाक्यं निर्मेयं भवति। यदि समास ज्ञानमस्ति चेत् तदानीम् अल्पेनैव तत्र वाक्य विन्यासेन अस्माभिः स्वीयः भावः प्रकटयितुं शक्यः। अतः समासः नितराम् अपेक्षितः अस्माकं सर्वेषां कृते। तर्हि समासः कुत्र भवति? समर्थापदविधिः इति सूत्रेण उच्यते। पदसंबंधी यो विधिः सः समर्थाश्रितो बोधव्यः इति। इदानीं स्लाइड्स् समाप्तम् अस्ति, किञ्चित् इतोपि निरूप्यते समासः कुत्र भवति इति। तर्हि समर्थापदविधि इति सूत्रविषये किञ्चित् अत्र निरूप्यते। पदसंबंधी यो विधिः सः समर्थाश्रितो बोध्यः इति तत् सूत्रार्थः। इदानीं तत् सूत्रं कीदृशमस्ति? यतोहि भगवता पाणिन्याचार्येण बहुविधानि सूत्राणि प्रणीतानि। संज्ञा च परिभाषा च विधिरियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम्। येषु षट् प्रकारकेषु सूत्रेषु समर्थापदविधिः इति यत् सूत्रमस्ति तत् सूत्रं कुत्र अंतर्भवति? किं वा संज्ञासूत्रम्, आहोसुत् परिभाषासूत्रं, कीदृशं सूत्रं? तर्हि अस्माभिः शाब्दिकैः कथ्यते समर्थापदविधि इति सूत्रं परिभाषासूत्रम्। तर्हि परिभाषायाः किं वा लक्षणं? यतोहि यावत्पर्यन्तं परिभाषायाः ज्ञानं न भवति तावत्पर्यन्तम् अस्माभिः परिभाषासूत्रम् इत्याकारकं ज्ञानं निरूपयितुं न शक्यते। तर्हि अनियमे नियमकारिणी परिभाषा। यत्र कश्चन अनियमः भवति तत्र नियमं कर्तुम् एव परिभाषासूत्रम् आयाति। तर्हि अनियमे नियमकारिणी परिभाषा। यथा भवन्तः ये अत्र सन्ति जानन्तु एकं सरलम् उदाहरणम्। इको यणच् इति सूत्रमस्ति। अत्यन्तं प्रसिद्धं सूत्रं। प्रायः तत् सूत्रस्य अर्थः सर्वैरपि ज्ञायते। तर्हि तस्य सूत्रस्य अर्थः भवति इकः स्थाने यण् स्याद् अचि संहितायाम् इति। अयमेव अर्थः अस्ति। इकः स्थाने यण् स्याद् अच् परे एवं रीत्या अर्थः इको यणचि सूत्रस्य नास्ति इति जानन्तु भवन्तः। प्रायः अध्ययन काले गुरवः अध्यापकः इका स्थाने यण् भवति अच् परे परत्वम् इति शब्दम् अवश्यं तत्र प्रतिपादयन्ति। वयं पृच्छामः सूत्रे तन्नास्ति कुतः आगतं? परे इत्याकारकः यः शब्दः श्रूयते स च शब्दः कस्मात् अधिगतः, कुतः वः आगतः? तर्हि अनुवृत्ति इति वक्तुं न शक्यते, अधिकारत्वेन तद् आगतम् इत्यपि वक्तुं न शक्यते। तर्हि कथम् आगतम्? आगन्तुमेव न शक्नोति। तस्मात् तद् विनैव सूत्रार्थः करणीयः भवति। तर्हि कथं क्रियते? इका स्थाने यण् स्याद् अचि एवम् उच्यते। तर्हि शब्दस्य शब्देन सह संबंधः सामीप्यः एव संबंधः भवति। नाम एकेन शब्देन अपरेण शब्देन सह संबंधः कीदृशः भविष्यति? सामीप्यः एव संबंधः। तर्हि प्रकृते एकम् उदाहरणं स्वीकुर्मः। सुधी उपास्यः इति। तर्हि सुधी उपास्य पश्यन्तु, इदानीं ये वैयाकरणाः सन्ति ते पश्यन्तु। प्रायः ग्रन्थेषु सुधी उपास्यः इति विसर्ग विशिष्टं पदं लिखितं भवति। आप लोग देखिएगा बाद में लघु कौमुदी को अथवा सिद्धांत कौमुदी को अथवा टीका ग्रंथों को देखिएगा कि लिखा क्या रहता है? सुधी उपास्यः, माने विसर्ग सहित उपास्यः लिखा रहता है। लेकिन वास्तव में विसर्ग रहित लिखना चाहिए। समझ रहे हैं ना? वास्तव में क्या लिखना चाहिए? सुधी उपास्य इति। तत्र विसर्गः भवितुं नार्हति। लेकिन अब आप कहेंगे कि शास्त्रकारों ने तो विसर्ग लगाया है, आप कैसे कह सकते हैं? आप बड़का विद्वान हो गए क्या? तो तर्क है, वहां पर युक्ति है, जिस युक्ति के आधार पर हम ऐसा कहते हैं। अब आप कहेंगे क्या युक्ति है? तो जरा सोचिए
कि शुद्ध्युपास्य यह प्रयोग बनता है। इस प्रयोग से पहले जा करके हम संधि करते हैं। तो जब शुद्ध्युपास्य प्रयोग होता है तो हम उसका विग्रह करते हैं, माने समास करेंगे तब जाकर के संधि होगी, है कि नहीं। तो सुधी भी उपास्य ये विग्रह हम करते हैं। लौकिक विग्रह क्या करते हैं शुद्धि उपास्य का, सुधी भी उपास्य माने सुधियों के द्वारा, विद्वानों के द्वारा जो उपासनीय है भगवान कृष्ण, वही सुधी उपास्य है। शुद्धि उपास्य भगवान कृष्ण। अब देखिए प्रकृति में आपने शुद्धि उपास्य का विग्रह किया सुधी भी उपास्य, और जो वैयाकरण है वो जानते हैं कि समास जो होता है वो लौकिक विग्रह वाक्य में नहीं होता है, वो अलौकिक विग्रह वाक्य में होता है कि नहीं। ये भी जान के रखिए। आपको पूछना चाहिए कि गुरुजी लौकिक विग्रह वाक्य में समास क्यों नहीं होता है, अलौकिक विग्रह वाक्य में ही क्यों समास होता है। अच्छा, लौकिक विग्रह वाक्य का अभिप्राय होता है लोके विदितम वाक्यम अथवा लौकिक ज्ञातः लौकिक लोके ज्ञातः विग्रहः लौकिक विग्रह, अथवा यस्य अस्माभिः व्यवहारः क्रियते सः विग्रह लौकिक विग्रह इत्युच्यते। यथा शुद्ध्युपास्यः इत्यस्य विग्रहः सुधीभिः उपास्यः इति क्रियते। अयं विग्रह लोके विदितः अस्माभिः युष्माभिः सर्वैरपि क्रियते। यश्च लोके अविदितः भवति विग्रहः असौ अलौकिक विग्रह कथ्यते। यथा सुधीभिः उपास्य सु एवं रीत्या यह विग्रह क्रियते, नाम यत् विभक्त्यन्तं पदं भवति सा विभक्ति पृथक् कृत्य अस्माभिः यदा विग्रह उच्यते तदानीं सः विग्रहः अलौकिक विग्रह इत्युच्यते। यथा सुधीभिः इति तृतीयान्तं पदमस्ति, अतः तृतीयां विभक्तिं पृथक् कृत्य अस्माभिः यदा उच्यते तदानीं तत्र अलौकिकत्वम् आयाति। तादृशस्य प्रयोगः अस्माभिः न क्रियते, अतः तस्य लोके व्यवहारः न भवति, अतः एव अलौकिक विग्रह वाक्यम्। एवं च अस्माभिः किं ज्ञातम्, अलौकिके एव विग्रहे वाक्ये समासः भवति, लौकिके कस्मान् न भवति इति चेत् लौकिके विग्रहे वाक्ये तत्र सुबन्तस्य वैयाकरण प्रतीति विषयत्वेपि वैयाकरणेतर प्रतीति विषयत्वं लौकिक विग्रह वाक्ये न भवति सुबन्तस्य इति कृत्वा वैयाकरण इतरेषां शास्त्रकाराणां शास्त्रज्ञानां सुबन्त प्रतीति विषयत्वम् आञ्जस्ये न भवतु, एतदर्थम् अलौकिक विग्रह वाक्यं क्रियते। किंच सुबन्तेन समासः भवति तर्हि सुबन्तत्वं स्पष्ट रूपेण अलौकिक विग्रह वाक्ये एव परिलक्ष्यते। तत्र लौकिक विग्रह वाक्ये वैयाकरणानां वेद्य विषयः भवति किंतु इतरेषां न भवति, तस्मात् लौकिक विग्रह अलौकिक विग्रह वाक्ये एव अस्माभिः समासः क्रियते। अच्छा, हम बता ये रहे थे कि विसर्ग विशिष्ट रूप साधु है कि नहीं है। तो अब देखिए सुधी भिस उपास्य सु किया, अब यहाँ पर आप समास करेंगे, तृतीया तत्पुरुष समास करेंगे। तो जैसे ही समास होगा, समास उत्तर काल में कृत तद्धित समासाश्च सूत्र से प्रातिपदिक संज्ञा हो जाएगी। प्रातिपदिक संज्ञा समनंतरमेव सुपो धातु प्रातिपदिकयोः सुप लुक हो जाएगा। एतावता सुधी पदोत्तर या तृतीया विभक्ति एवं च उपास्य पदोत्तर या प्रथमा विभक्ति उभयोः विभक्त्योः तत्र सुपो धातु प्रातिपदिकयोः इत्यनेन लुक भवति, एवं च लुक माने लोपः भवति। तर्हि किम् अवशिष्टं, सुधी उपास्य इत्येव अवशिष्टम्। अस्याम् अवस्थायाम् अस्माभिः तत्र संधि कार्यं क्रियते, यतोहि संधि समासे तावत् नित्यः भवति, तस्मात् तत्र विसर्गस्य प्रतीतिः कथं भवितुमर्हति। किन्तु प्रायः भवन्तः पश्यन्तु विसर्गः तत्र भवति ग्रन्थेषु,
तर्हि तत्र तस्य कथं संगति विसर्गस्तु समासे कृते समासे संधे नित्यत्वात् तत्र विभक्त्युत्पत्ति समास समनन्तरमेव न भवति संहिताकार्यस्य तस्य अंतरंगत्वात् संहिताकार्ये सत्येव पदस्य प्रातिपदिक संज्ञायां समुदायस्य समुदायात् विभक्त्युत्पत्तिर्भवति तर्हि संहिताकार्यं सुपविभक्ति उत्पत्त्यनन्तरम् उत्पत्तिपर्यन्तं न प्रतीक्षते ततः प्रागेव तत्र भवत्येव एवञ्च तत्र आदौ नाम तत्र संधि कृत्वा अनन्तरं विसर्ग विशिष्टस्य प्रयोगः तत्र कर्तुं शक्यः सा तु प्रक्रियादशा अस्ति तत्र अपदं न प्रयुञ्जीत इत्यस्य स्मरणीयम् इति लिखति तत् सत्यं तत्र प्रक्रियादशायां सर्वैरपि अपदमेव प्रयुज्यते भो तत्र अस्माभिः प्रक्रिया एव प्रतिपाद्यते अतः सुधी उपास्यः इति यत् तत्र वाक्यम् अस्ति तदतु प्रक्रियादशायां लिखितमस्ति तत्र पदं नास्त्येव तत्र किञ्च सुधी उपास्य इति इत्यस्य साधुत्वमेव न वक्तुं शक्यते कुत्र अन्वयः भवति तत्र उपास्यः इत्यस्य अन्वयः एव कर्तुं न शक्यते सुधीभिः इत्यत्र तृतीयान्तत्वं यावन्न भवति तावत्पर्यन्तं तस्य साधुत्वमेव नहि सुधी इत्यस्य पदत्वं नास्ति किल उपास्य इत्यस्य पदत्वं भवान् प्रतिपादयति चेदपि सुधी इत्यस्य पदत्वं नास्ति अतः तत्र प्रक्रियादशायां सर्वत्रापि अपदत्वमेव भवति इदानीं कारकः इति साध्यते चेत् तदानीं त्रिधातुः भवति प्रकृतिप्रत्ययः भवति तस्याम् अवस्थायाम् अपदत्वमेव भवति एवं किल तर्हि अत्र यदा शुद्ध्युपास्यः भवति तदानीमेव तत्र तादृशः प्रयोगः भवति भवतु दूरे गतं तर्हि मम अत्र प्रतिपाद्यः विषयः एवमस्ति सुधी उपास्यः इत्यत्र अचि सति यणादेशः भवति तर्हि स च यणादेशः धकारोत्तरवर्तिनः इकारस्यापि भवितुमर्हति उपास्य घटकस्य उकारस्यापि भवितुमर्हति कस्य वा स्यात् इति अव्यवस्था तर्हि परिभाषाया लक्षणं मया कृतम् अनियमे नियमकारणे परिभाषा नियमः अनियम घटक नियम शब्दार्थः तत्र व्यवस्था एव तर्हि अव्यवस्थायां व्यवस्था संपादनम् अस्माभिः अत्र परिभाषा सूत्रे क्रियते तर्हि सुधी उपास्य इत्यत्र पूर्वस्य परस्य व्यवहितस्य अव्यवहितस्य सर्वत्रापि यण प्रसक्तं तन्मा भूत् अतः व्यवस्थां कल्पयितुं व्यवस्थां कर्तुं परिभाषा सूत्रं तस्मिन्निति निर्दिष्टे पूर्वस्य इति उपतिष्ठते तर्हि तत्परिभाषा सूत्रस्य अर्थस्तु एवं भवति औपश्लेषिकाधिकरण सप्तम्यन्त पद घटित शास्त्रे अव्यवहितस्य पूर्वस्य उपस्थितिः भवति इको यणचि इत्यस्मिन् सूत्रे अचिति पदम औपश्लेषिकाधिकरण सप्तम्यन्तं पदं भवति तस्मात् औपश्लेषिकाधिकरण सप्तम्यन्त पद घटित शास्त्रे अव्यवहितस्य पूर्वस्य उपस्थित्या सूत्रार्थः इदानीं लक्ष्य संस्कारकः संजातः नाम अजव्यवहित पूर्वत्व विशिष्टस्य इकः यण् भवति एवं रीत्या अर्थः यदा क्रियते तदानीमेव तत्र शास्त्रत्वम् आयाति यतो हि शास्त्रं नाम अप्रामाण्य ज्ञानानास्कन्दित यद् ज्ञानं भवति तदेव ज्ञानं शास्त्रं प्रददाति शास्त्रम् अप्रामाण्य ज्ञानानास्कन्दित बोधोपयोगिता भवति शास्त्रे तर्हि अप्रामाण्य ज्ञानानास्कन्दित बोधजनकम् इदानीं भवति शास्त्रं यदा परिभाषा सूत्रेण विधिसूत्रं संस्कारितं भवति इति तथैव प्रकृतेपि समर्थापद विदिदमपि सूत्रं परिभाषा सूत्रं यत्र अव्यवस्था भवति तत्र एषा परिभाषा नियमं करोति तर्हि कुत्र अव्यवस्था अस्ति यत् पदसंबंधी यो विधिः यत्र एकार्थी भाव रूप सामर्थ्यं भवति तत्रैव तत्र समासः भवति एकार्थी भावस्य सरलार्थः यदि उच्यते चेत् समस्यमान पदानां परस्परान्वयः एव तत्र एकार्थी भाव पदेन अस्माभिः उच्यते सामर्थ्ये सत्येव समासः भवति तर्हि सामर्थ्यं यदा भवति
तदा समासः सामर्थ्यं नाम समस्यमानानां पदानाम् अथवा समस्यमानयोः पदयोः परस्परान्वयः एव सामर्थ्यं। यथा राज्ञः पुरुषः इत्यत्र राजपदार्थस्य पुरुषपदार्थे पुरुषपदार्थस्य राजपदार्थे इति स्वस्वामिभावत्वावच्छिन्न संबंधेन परस्परान्वयः अस्ति, अतः तत्र सामर्थ्यस्य सत्वात् समासः प्रवर्तते। किन्तु यदि अन्यद् वाक्यं वयं स्वीकुर्मः, यथा देवदत्तः राज्ञः पुरुषः यज्ञदत्तस्य, एवं वाक्यं स्वीकुर्मः। देवदत्तः राज्ञः पुरुषः यज्ञदत्तस्य। अस्मिन् वाक्ये राज्ञः राजपदार्थस्य पुरुषपदार्थस्य च परस्परान्वयः नास्ति, यतो हि पुरुषपदार्थस्य यज्ञदत्ते अन्वयः एवं च राज्ञः पदार्थस्य तत्र देवदत्ते अन्वयः। इदानीं समस्यमानयोः यत्र चिकीर्षित समासः यत्र समासः चिकीर्षितः राजपुरुषयोः तयोः द्वयोः अत्र परस्परान्वयः नास्ति, तस्मात् अत्र समासः न भवति। इदानीं यदि समर्थापदविधि इत्याकारिका परिभाषा न स्यात् तदानीम् अत्रापि समासः स्यात्। अत्र समासः मा भूत्, एतदर्थं समर्थापदविधि इति सूत्रम् आवश्यकम्। एतावत् भवतु, एतावत् पर्यन्तम् एव प्रतिपाद्य विरमामि। अत्र किं तत्र संहिताया अभावः। इदानीं धीरजम् अहम् एवं करोमि, अनम्यूट् करोमि, सः किं वक्तुम् इच्छति वक्तुं पारयति। धीरजा उपरि हस्तं करोतु, तदानीमेव अहं म्यूट् कर्तुं शक्नोमि। कुत्र अस्ति भवतः? वीर सनातन महोदयः। धीरजः वदतु। हरि ओम्। नमामि आचार्य। तत्र शुद्धि उपास्य इति विषये मया उक्तं यत् संहितायां विषये अचि तत्र अस्ति न इको अनचिका स्थाने यन्स्यादचि संहितायां विषये, तत्र मया उक्तं यत् संहिता अर्थात् अत्यधिक सन्निधि सन्निकटता स्यात् ध इत्यस्य व्यवधान कारणात् तत्र संहिता न मिलति। भवतः यः प्रश्नः अस्ति मया अवगतः। इदानीं भवन्तं प्रश्नम् अनुद्य प्रतिपाद्यते। क्षणं तिष्ठतु। भवतः अत्र अयं प्रश्नः, तत्र संहिताधिकारः अस्ति। संहितानाम् अत्र संहिता इत्यनेन किं स्वीक्रियते? अर्धमात्राकालिक व्यवाय शून्यत्वाभावः इति किल। संहिता पदार्थः कः? अर्धमात्राकाल व्यवाय शून्यत्वाभावः यत्र भवति तत्रैव संहिता भवति। इदानीं भवतः अत्र आशयः कदाचित् सुधी उपास्यः इत्यत्र उकारस्य इकारस्य उभयोः संहिता अस्ति, किन्तु व्यवहितांशे संहिता न भवितुमर्हति इत्येव किल। आमाम् एवं भवतु समीचीनं। तर्हि संहिताधिकारस्य वस्तुतः भाष्ये प्रत्याख्यानमस्ति। अत्र औपश्लेषिकाधिकरणेनैव इष्टसिद्ध्या संहिताधिकारस्य प्रत्याख्यानं कृतमस्ति। अवगतं वा? नाम संहिताधिकाराभावेपि इष्टसिद्धिर्भवति। तर्हि संहिताधिकारः यतो हि पाणिन्याचार्येण कृता अस्ति इति कृत्वा तस्य तत्र औचित्यमस्ति। वस्तुस्तु औपश्लेषिकाधिकरण सप्तम्या स्वीक्रियमाणे एव संहिताधिकारस्य तत्रैव पर्यवसानं भवति। यदा भवन्तः संहिताधिकारं पठन्ति महाभाष्ये तस्य प्रत्याख्यान प्रकारः निरूपितः अस्ति। अतः एवं भवदुक्तरीत्या तत्र सकारोत्तरवर्तिनः उकारस्य स्थाने संहिताधिकार कारणात् प्राप्तिर्नास्ति। अस्तु अंगीक्रियते पाणिनीय पक्षे, नाम यदा तस्य सूत्रमस्ति, किंतु यदा भाष्यकारस्य तत्र मतम् अंगीक्रियते तदानीं तु तत्रापि प्राप्तिरस्त्येव। नाम सकारोत्तरवर्तिनः उकारस्य धकार व्यवधाने भी प्राप्तिरस्त्येव।
तदर्थम अवश्यम परिभाषायाः आश्रयणं करणीयं भवति। ज्ञातम्। एवं वीर नमामि। सनातन जी बोलिए। वीर सनातन जी। जी नमो नमः। सर्वप्रथम तो आधुनिक पाणिनि हमारे विश्वविद्यालय के यदुवीर सर को अरे नमस्कार। अरे नहीं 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 नहीं, बहुत नहीं, बहुत धन्यवाद कि समय आपने षण्मासिक पाठ्यक्रम को समाप्त किया। हार्दिक बधाई आपको और साधना भगनी को भी, और समस्त इसमें लगे हुए जितने हमारे महाविद्यालय के प्राचार्यगण हैं उनको भी नमामि, प्रणाम करता हूँ। आज का जो विषय था इतना बहुत अच्छा आज हमको समझ में आया। और 2-3 प्रश्न है मेरा कि ये जो समास है इसका जो नामकरण होता है, बहुब्रीहि, कर्मधारय, द्वंद्व, तो बहुब्रीहि कहने का क्या मतलब, ऐसा नामकरण क्यों हुआ? ये बहुत दिन से मेरे मन में था, पूछता, लेकिन आज आ गया विषय, तो इस पे थोड़ा प्रकाश डालें। और दूसरा औपलेशिक पद जो होता है ये क्या? जी जी, ये सब थोड़ा स्पष्ट करें महाराज। जी जी जरूर कोशिश करते हैं। जी आपका आपके दो दो जिज्ञासाएं हैं। पहला तो जी ये है कि नामकरण के पीछे क्या अभिप्राय है। जी एतादृशं नामकरणं किमर्थं क्रियते, यथा कर्मधारयः एवं च द्वन्द्वः तत्पुरुषः जी बहुव्रीहि, जी तत्र नामकरणे किं वा बीजम्। जी तो तत्र मन्येऽहं किञ्चित् तत्र बीजं प्रतिपादयितुं शक्यते, किंतु ततः प्राक् एवं वक्तुम् इच्छामि, माने ये कहना चाहता हूं कि जी जी संज्ञा करने में पाणिनि भगवान स्वतंत्र है। नाम गाम स्वतंत्र, योर मिथा। एक सेकेंड, माने पाणिनि कोई भी संज्ञा करने में स्वतंत्र है। स्वतंत्रस्य स्वतंत्रेच्छस्य मुनेः नियंत्रयितुं कर्तुम् अशक्यत्वात्। वो स्वतंत्र हैं, जैसे हम लोग स्वतंत्र होते हैं, अपने बच्चे का कुछ भी नाम रख दें, कोई रोकेगा क्या? चिंटू नहीं। मिंटू पिंटू सिंटू कुछ भी रख देते हैं, रखते हैं कि नहीं? जी जी अब जी जी आप कहें कि भगवान भगवान पाणिनि ने टी संज्ञा की है, काहे टी जी संज्ञा कर दी है, मी संज्ञा हाँ, कर देते, घूस कुछ और कर देते, तो संज्ञा जी के पीछे भगवान पाणिनि का कोई मकसद नहीं है। हाँ, अन्वर्थ जो संज्ञाएं हैं, कल जी भी इस विषय में प्रश्न हुआ था, अन्वर्थ जो संज्ञाएं होती है उनको करने में पाणिनि की कुछ ना कुछ माने मनसा जी होती है कि इस मनसा जी से मैंने ये संज्ञा की है। जी हालांकि यहाँ पर जो बहुब्रीहि है, ये जी बहुब्रीहि नामकरण से द्वितीयार्थ तृतीयार्थ चतुर्थ्यर्थ पंचम्यर्थ षष्ठ्यर्थ सप्तम्यर्थ बहुब्रीहि समासों का ज्ञान हो जाए, जी इसलिए बहुब्रीहि नामकरण किया है। जी जी देखिए, बहवः व्रीहयः यस्मिन ऐसा भी कह सकते हैं, जी बहवः जी व्रीहयः यस्य ऐसा भी कह सकते हैं, है कि नहीं? जी बहवः व्रीहयः यस्मै ऐसे भी कह सकते हैं। तो सभी प्रकार की व्युत्पत्ति माने द्वितीयांत तृतीयांत इत्याकारक जो बहुव्रीहि समास होते हैं, सभी जी समासों का उपादान एक ही नाम से हो जाए, एतदर्थम वाह मन्ये हम भगवान पाणिनि ने इस प्रकार बहुब्रीहि समास बहुब्रीहि नामकरण किया है, ऐसा मुझे प्रतीत होता है। यदि और जी कुछ भी इसमें मिलता है तो उसका स्वागत किया जाएगा। अच्छा, जी दूसरा आपने कहा औपश्लेषिका अधिकरण। जी 3 प्रकार का अधिकरण व्याकरण के ग्रंथों में मिलता है। जी जब जी आप आधारोधिकरणम सूत्र पढ़ेंगे तो वहां पे जी अधिकरण 3 प्रकार का है, वैषयिक अधिकरण, अभिव्यापक अधिकरण और औपश्लेषिका अधिकरण। औपश्लेषिक का मतलब होता है समीप संबंधा इत्यर्थ। जी सामान्य रूपेण उपनाम समीपः समीपे और श्लेषः नाम संबंधः एवं च समीपकृत संबंधः समीपकृतं संबंधम आदाय यत्र सप्तमी भवति सा सप्तमी औपश्लेषिका अधिकरण सप्तमी उच्यते। एवं वाह ठीक। जी जी नमो नमः। नमस्कारः। चलिए, सुदर्शन बोलो क्या है। अच्छा, दीपक भी कुछ बोल रहे हैं, सुदर्शन बोलो। हाँ जाएंगे, क्लास चल रहा है जी इसलिए। जी गुरुजी। बोलिए। गुरुजी विसर्ग संबंधित कुछ है गुरुजी। हाँ बोलो। जो शुद्धि उपास्य में तो सुपो धातु प्रातिपदिक को इतने न लोपः जायते, हम्म, अनंतरम
एक देश विकृतम अन्यवत अन्येन परिभाषया तो पुनः स्वादिकार्ये भवितुम् अर्हति। अतएव शुद्धि उपास्य इत्यत्र विसर्गः श्रूयते किल। जी जी। हाँ, तो आपका प्रश्न क्या है, मैंने प्रश्न पूछना क्या चाह रहे हैं? ये जो आपने गुरुजी बताया यही तो हम कि बता ही चुके हैं। जी हाँ, तो ये तो जब शुद्धि उपास्य है तो विसर्ग युक्त तो साधु है गुरुजी, फिर इस परिभाषा के अनुसार। बेटा हमने कहाँ के लिए बात की है, प्रक्रिया अवस्था में विसर्ग लगा हुआ है कि नहीं आपके ग्रंथ में? जी जी लगा है कि नहीं? प्रक्रिया जी अवस्था गुरुजी। में उपास्य मात्र से विभक्ति कैसे आएगी? जी ना, पूर्व में तो प्रक्रिया दशा में तो फिर विसर्ग तो हाँ क्षमा आएगी कीजिएगा गुरुजी, है। समझ नहीं पाए थे उस समय गुरुजी, इसलिए। आप समझ गए कि नहीं? जी जी। एवं। हाँ दीपक पूछे। दीपक बोलिए। दूसरा दिले तो उकड़े पत्ते ऊपर बादे पट्टे खाली विजय भूषण जी क्या बोल रहे हैं? म्यूट हो जाइए। जी बोलिए। नमांसि गुरुभ्यः। गुरुजी नमस्ते। अतीव उत्कृष्टः कक्षा आसीत् गुरुजी। महाभाष्ये मम प्रीतिः अस्ति गुरुजी, अतः गुरुजी एषः विषयः शोध अनुगुणं भविष्यति खलु, मतलब तत्र न्यूनता, यतोहि मम आरम्भे अपि आसीत् देशसूत्रे सूत्रेषु स्थानिवत् सूत्राणाम् इति कृत्वा महाभाष्यम् अवलम्ब्य एव आसीत् मम विषयः, परन्तु तत्र गुरवः उक्तवन्तः